अथ शिक्षापादोदकस्थलम् गुरुशिष्यमयं ज्ञानम् गुरुशिष्यमयम् ज्ञानम् शिक्षा योगिन मीर्यते समरसत्वं हि तयो समरसत्वं हि शिक्षापादोदकं स्मृतम् शिक्षापादोदकं स्मृतम् मथिता शास्त्र जलदे मथिता शास्त्र जलदे युक्तिमन्थान वैभवात् युक्तिमन्थान वैभवात् गुरुणा लभ्यते बोध गुरुणा लभ्यते बोध सुधासु मनसां गणैः सुधा सुमनसां गणैः चन्द्रमुद्भूता ज्ञानचन्द्र समुद्भूता परमानन्दचन्द्रिका परमानन्दचन्द्रिकाम् पश्यन्ति परमाकाशे पश्यन्ति परमाकाशे मुक्तिरात्रौ महाधियः रात्रौ महाधियः दृष्टे तस्मिन् परानन्दे दृष्टे तस्मिन् परानन्दे देशकालादिवर्जिते देशकालादिवर्जिते द्रष्टव्यं विद्यते नान्यत् द्रष्टव्यम् विद्यते नान्यत् श्रोतव्यं ज्ञेयमेव वा श्रोतव्यं ज्ञेयमेव आत्मानन्देन तृप्तस्य आत्मानन्देन तृप्तस्य कास्पृहा विषये सुखे कास्पृहा विषये सुखे गङ्गाजलेन तृप्तस्य गङ्गाजलेन तृप्तस्य कुपतो ये कुतो रतिः कुपतो ये कुतो रतिः यस्मिन् yes, प्राप्त कल्लोले यस्मिन्न yes, प्राप्त कल्लोले सुख सिन्धौनि मज्जति सुख सिन्धौनि मज्जति सामरस्यान् महायोगी सामरस्यान महायोगी तस्य सीमा कुतो भवेत् तस्य सीमा कुतो भवेत् गुरुप्रसादचन्द्रेण गुरुप्रसादचन्द्रेण निष्कलङ्केन चारुणा निष्कलङ्केन चारुणा यन्मनः कुमुदं नित्यं यन्मनः कुमुदं नित्यं बोधितं तस्य को भ्रमः बोधितं तस्य को भ्रमः इति शिक्षापादोदकस्थलम्